इदानीं वयम् अस्माकम् आन्ध्रप्रदेशस्य पञ्चमप्रान्तसम्मेलने स्मः। तत्रापि समारोपकार्यक्रमे अत्र सोत्साहम् उपविष्टवन्तः। अत्र अस्माकम् उपवेशनस्य मूलभूता भवति अस्य आश्रमस्य स्वामिनी श्री राजमाता बल्लमाम्बा। संस्कृतभाषां यदि वयं शक्तिरूपेण पश्यामः, सरस्वती देवी, दुर्गा भवतु, जगन्माता इति वयं पूजयामः, तादृश्याः अथवा तादृशी शक्तिस्वरूपिणी अस्माकं राजमाता बल्लमाम्बा अस्ति। यतः वयं नगरात् अतीव दूरे अत्र आगत्य एकम् अद्भुतं प्रपञ्चं प्रविष्टवन्तः। अत्र अस्माकं इदम् एकं शक्तिकेन्द्रं। वयं सर्वे संकल्पं, शक्तियुतसंकल्पं धारयितुम् अत्र समागताः। तदर्थं मूलभूता वर्तते अस्माकं राजमाता बल्लमाम्बा। तस्याः कृते अस्माकं सर्वेषां पक्षतः साष्टांगपूर्वक नमस्समाञ्जलिं समर्पयामः। वयं सर्वे मनसा वाचा कर्मणा च। यतः सम्मेलनस्थानं कुत्र भवतु इति बहु चिन्तनानि आसन्। कुत्रापि न भवति, न शक्यते, तादृशसमये इदं स्थानं प्राप्तम् अस्माभिः। अतः इदम् एकम् ईश्वर संकल्प कारणेनैव सञ्जातं। तत्र मूलभूता वर्तते एषा माता राजमाता। तादृशस्थाने वयम् उपविष्टवन्तः। इदानीं समारोपकार्यक्रमे स्मः। अस्मान् उद्बोधयितुं ज्येष्ठाः अनुभवशालिनः संस्कृतभारत्याः कार्यकर्तारः समागताः दिनद्वयमपि। अस्मिन् समारोपसन्दर्भे कार्यकर्तृद्वयम् अत्र अस्ति। तत्र अस्माकं प्रान्त अध्यक्षमहोदयः श्री जन्नापट्ल कुमारचन्द्रशेखर महोदयः, तथैव अस्माकं दक्षिणमध्यक्षेत्रस्य संघटनमन्त्री। दक्षिणमध्यक्षेत्रं नाम आन्ध्रप्रदेशः, तेलङ्गाना, कर्नाटकमध्ये दक्षिणकर्नाटक, उत्तरकर्नाटक प्रान्तचतुष्टयम् आहत्य दक्षिणमध्यक्षेत्रम् इति वदामः। तस्य संघटनमन्त्री नागराज महोदयः द्वौ आगतवन्तौ स्तः। अहं तौ द्वौ सविनयं वेदिकां प्रति आगच्छतु इति प्रार्थयामि। सर्वेभ्यः प्रणामः। वयं दिनद्वयम् अत्र मिलित्वा सम्मेलने भागं गृहीतवन्तः। प्रायः सर्वजनपदेभ्यः अत्र प्रतिनिधयः समागताः। अस्मिन् पवित्रक्षेत्रे वयं सम्मेलने भागं गृहीत्वा विविधज्येष्ठानां मार्गदर्शनं च प्राप्य स्वकार्यक्षेत्रं गच्छन्तः स्मः। वयम् अग्रिमसम्मेलनात् पूर्वं किं करणीयम्, अस्माकं संस्कृतभारत्याः स्वरूपं कथं भवितव्यम् इति विषये अपि वयं सङ्कल्पं कृतवन्तः। एतस्मिन् सन्दर्भे समारोपकार्यक्रमे उपस्थितयोः द्वयोः ज्येष्ठयोः परिचयं कर्तुम् इच्छामि। अस्माकम् अध्यक्षमहोदयस्य परिचयः जातः। जन्नापट्ल कुमारचन्द्रशेखर महोदयः गुण्टूर् मध्ये निवसति। नागराजमहोदयस्य परिचयः अनौपचारिकरूपेण जातं स्यात्। श्री नागराजमहोदयः मूलतः कर्नाटकीयः अस्ति। इत्युक्ते कर्नाटकराज्ये जन्म प्राप्तवान्। 28 वर्षेभ्यः संस्कृतभारत्याः पूर्णकालिकः। महोदयः कर्नाटके भिन्नभिन्नदायित्वेषु कार्यं कृतवान्। पूर्णकालिकत्वेन इत्युक्ते भिन्नभिन्नजनपदेषु कार्यं कृत्वा कर्नाटकराज्यस्य सङ्घटनामन्त्री इति दायित्वे आसीत्। इदानीं महोदयः अस्माकं दक्षिणमध्यक्षेत्रस्य दायित्वे अस्ति। महोदयः बहुवारं भिन्नभिन्नसन्दर्भेषु भिन्नभिन्नजनपदेषु पर्यटनं कृतवान्। अस्माकमपि वयं यत्र स्मः तत्र जनपदं प्रति आगच्छतु इत्युक्ते महोदयः आगच्छति, मार्गदर्शनं करोति।
इदानीं महोदयः एतस्मिन् कार्यक्रमे अस्मभ्यं मार्गदर्शनं करिष्यति। महोदयस्य केन्द्रं बेङ्गळूरु अक्षरम् इति यः कार्यालयः अस्ति तत्र महोदयः निवसति। इदानीं अहम् अध्यक्षमहोदयं मार्गदर्शनं करोतु इति प्रार्थयामि। मित्राणि, ह्यः मध्याह्नतः एतावत्पर्यन्तं बहून् विषयान् श्रुतवन्तः, बहुविधम् अनुभवं प्राप्तवन्तश्च। यद्यपि मध्याह्ने प्रारम्भः भवति इति उक्तवन्तः एते, तथापि प्रायः ह्यः प्रातः आरभ्य कार्यकर्तॄणाम् आगमनस्य शुभकार्यं प्रचलति स्म। प्रातः एव आगतवन्तः, अल्पाहारः समाप्तः, अनन्तरं किं करणीयं, किमपि कार्यं नास्ति, कर्तुमपि किमपि न जानीमः, अत्र बहिर्गन्तुम् अवकाशः नास्ति। मध्याह्नभोजनपर्यन्तम् आतपम् आस्वादयन्तः आसन् सर्वे जनाः। परस्परपरिचयः नास्ति, कर्तुं धैर्यमपि नासीत्। मम भाषायां दोषाः स्युः कदाचित्, एषः दोषं गृह्णीयात् इति कश्चन भ्रमः, किञ्चित् भयमपि आसीत्। कथञ्चित् केचन अन्येषां परिचयं प्राप्तवन्तः, केचन स्वीयपरिचयम् उक्तवन्तः किञ्चित् धैर्यं कृत्वा। तद् दृष्ट्वा ओ एषः एवं वदन् अस्ति, अत्र एकाक्षरदोषः अस्ति, अहमपि वदामि अक्षरद्वयदोषं भवति खलु, तावदेव खलु इति कृत्वा अन्येषां परिचयं प्राप्तुं स्वपरिचयं दातुमपि प्रयत्नं कृतवन्तः। किञ्चिदेव प्रयत्नम् अभवत्। अत्र प्रायः 30,100 जनाः अस्मिन् सम्मेलने भागं गृहीतवन्तः कार्यकर्तृरूपेण। 30,100 जनानां परिचयः मम कृते अस्ति। कति जनाः वक्तुं शक्नुवन्ति? परिचयं प्राप्नुमः चेत् खलु वक्तुं शक्नुमः। अन्येषां परिचयं वयं प्राप्नुमः चेत् मम 10 जनानां परिचयः अभवत् अत्र आगमनानन्तरं, मम तु 20 जनानां परिचयः अभवत् अत्र आगमनानन्तरम् इति वक्तुं शक्नुमः। अहं साक्षात् 30,100 जनान् पृच्छन् अस्मि। 10 जनानां परिचयः अभवत् अत्र आगत्य। कति जनाः सन्ति हस्तम् उत्थापयन्तु। भवतां सर्वे पूर्वपरिचिताः एव। इदानीम् आगत्य नूतनानां परिचयः नास्ति। 20 जनानां परिचयः अभवत्। सम्मेलनस्य लक्ष्यं तदेव। अत्र आगत्य परस्परसम्भाषणे अपि गृहविषयाणां भाषणम् अल्पं कृत्वा संस्थायाः विषये भवतः प्रान्ते किं प्रचलति, कथं प्रचलति, अस्माकं प्रान्ते एवं प्रचलति इति परस्परभाषणं, तेन कार्यम् अवश्यं वर्धते। एषः अनुभवः। एतेन मार्गेण अत्र कार्यम् एवं प्रचलति, मम प्रान्ते किमर्थं न प्रचलति? अहं बहु कार्यं कुर्वन्नेव अस्मि, कुर्वती अस्मि, तथापि कार्यं कथं न प्रचलति, न वर्धते? तत्र सः महत् कार्यं करोति, किन्तु कार्यं न वर्धते। मम सविधे अहम् अल्पमेव कार्यं करोमि, महत् कार्यं वर्धते इत्यादि चिन्तनं भवति। एतादृशचिन्तनार्थं सम्मेलनं। वेदिकायां भाषणानि बहूनि भवन्ति। तेषु भाषणेषु एकैकस्य कृते 5% विषयाः एव योग्याः भवन्ति। सर्वान् मनसि स्थापयित्वा एते वदन्ति। अत्र सर्वविषयान् स्वीकृत्य कर्तुम् अस्माकं शक्तिः न भवति। तत्र 5 विषयान् स्वीकृत्य कर्तुं शक्तिः भवति एकस्य, अन्य 5 विषयान् स्वीकृत्य अन्य स्वीकृत्य अन्यस्य भवति। किन्तु परस्परभाषणेन, नूतनानां परिचयेन बहुविधं कार्यं वर्धते। एतस्य परिचयः मम कृते अनन्तपुरे अभवत्, एतस्य परिचयः कडपमध्ये अभवत् इत्यादि चिन्तनेन कार्यम् एतादृशं वर्धते। तत्र कार्यं चलति, मम प्रान्ते नास्ति, मम अपमाननं।
इति भावना भवति। सः बहुकार्यं कुर्वन् अस्ति तथापि न वर्धते, मम समीपे अल्पकार्येण अपि कार्यं वर्धते इत्युक्ते अत्र जनाः तादृशसहकारिणः इति भावः अपि भवति। एतादृशभावना वर्धनार्थम् एतादृशसम्मेलनानि आयोजयन्तः स्मः। यतः वयं यदा गतवन्तः सम्मेलने भागं ग्रहीतुम् आरम्भकाले तदा एवमेव परिचयः भवति, एतावन्तः जनाः सन्ति वा इति अहमेव आश्चर्यम् अनुभूतवान्। प्रथमसम्मेलने प्रायः 400 जनाः आगतवन्तः विजयवाटिकायां। प्रथमसम्मेलनं सर्वेषां परिचयः अभवत्। स्वयं भवति कार्यं कुर्मः चेत् कार्यं भवति, महोदय यदिच्छति यद् आवश्यकं तदावश्यकं तदावश्यकं का भवान् कः मम नाम चन्द्रशेखरः इत्यादि वदन् परिचयः भवति। एतावन्तः जनाः सन्ति वा इति धैर्यम् आगतम्। अनन्तरं कतिचन वर्षाणाम् अनन्तरं गुण्टूरु मध्ये चालितवन्तः 1200 जनाः आगतवन्तः। सर्वे कार्यकर्तारः न, सर्वे संस्कृतभारतीजनाः तावदेव। 1200 जनेषु प्रायः 200 वा 250 वा कार्यकर्तारः भवन्ति। तेषां तु पूर्वपरिचयः एव अस्ति अस्माकं। बहूनाम् एतादृशरूपेण परिचयः अभवत्। अतः श्रीकाकुळं जनः अपि अनन्तपुर जनः जानाति। तेन कारणेन परस्परपरिचयेन यदा मिलति पुनः समावेशेषु कार्यकर्तृ समावेशाः भवन्ति। इदानीम् एतस्मिन् मासे आगामि मासे वा एतस्मिन् मासे वा पुनः समावेशः अस्ति। तत् सम्मेलनं सर्वेषाम् आगमनं भवति, मुख्यकार्यकर्तॄणां समावेशः कश्चन भवति। तत्र यदा आगच्छति तत्र दृष्टवान् खलु एष एव खलु एतस्य मेलनम् अभवत् इत्यादिकं चिन्तयति, आनन्दम् अनुभवति। कार्यस्य वर्धनं कथं करणीयमिति चिन्तयति। तदर्थं सम्मेलनानि भवेयुः इति अस्माकं चिन्तनं। विशिष्य आरम्भे उक्तवन्तः जनपदे जनपदसम्मेलनं भवति एकस्मिन् वर्षे, अनन्तरवर्षे सर्वजनपदान् योजयित्वा प्रान्तसम्मेलनं भवति, अनन्तरवर्षे सर्वप्रान्तान् योजयित्वा अखिलभारतसम्मेलनं भवति। एषा एका प्रक्रिया। वर्षत्रयानन्तरं पुनः वर्षत्रयानन्तरं पुनः एवं भवति। तावदभ्यन्तरे किं कार्यं वर्धितम् अस्माकं प्रान्ते? पूर्वपरिचितः आगतवान् न वा? तस्य किमभवत्? सः कथं नागतवान्? झटिति दूरवाणी कुर्मः, तस्य परिचयः अस्ति इति कारणतः आगमनपूर्वमेव भवान् आगच्छति वा इति पृष्ट्वा कुर्मः। आगमनेन आनन्दम् अनुभवामः। एतावन्तः कार्यकर्तारः वयं कर्तुं शक्नुमः, संस्कृतभारतीकार्याणि कर्तुं शक्नुमः, कार्यं वर्धयामः इति चिन्तनं भवति। अतः इदानीं भवन्तः यत् प्रसादम् एतावत्पर्यन्तं प्राप्तवन्तः, ह्यः मध्याह्नादारभ्य एतावत्पर्यन्तं तस्य सारभूतं विषयम् अचिरे प्राप्स्यन्ति। किन्तु प्रान्ते कार्यं क्रमशः वर्धते। यथा ह्यः सायङ्काले रमणमूर्तिमहोदय उक्तवान्, आरम्भकाले वयं केवलं सम्भाषणशिबिरं, सम्भाषणं सम्भाषणं सम्भाषणं, संस्कृतेन सम्भाषणं कुर्मः सम्भाषणमेव प्रचलति स्म, अन्यत् कार्यमेव नास्ति। प्रान्ते सर्वत्र सम्भाषणशिबिरं भवतः प्रान्ते अभवत् वा? अभवत्। 10 दिनानां भवत् वा? अभवत्। क्वचित् तेषु दिनेषु अपि प्रातः घण्टाद्वयं सायं घण्टाद्वयं 5 दिनेषु समापयन्ति स्म। एतद् गणनायां नास्ति, निष्कासयामः। 10 दिनानाम् अभवत्, तथापि नियमरूपेण तत् नाचलत् इति कारणतः न भवति। 15 दिनानां प्रचलति, तदपि निष्कासयामः गणनायां। 10 दिनानि घण्टाद्वयं सम्पूर्णं प्रचलति चेदेव गणनायां भवति। विशिष्य पाठशालायां न भवेत्, बहिः समाजे भवेत्, समाजे जनानां कृते भवेत्। एकैकवर्षम् एकैकविधम्। एतस्मिन् वर्षे छात्राणां कृते पाठशाला छात्राणामेव, पाठशाला कलाशालायां चेत् गणना न भवति, पाठशालायामेव। अनन्तरवर्षे कलाशालायामेव, अनन्तरवर्षे समाजे एव, पाठशालायां कलाशालायां नास्ति। एतादृशं चिन्तनं भवति स्म। अत्रापि एतस्मिन् आश्रमे 20सहस्रतमे वर्षे
श्रीनिवास महोदयः इति अस्ति। सः अत्र आगत्य शिबिरं चालितवान्, भगवद्गीतां पाठितवान्। नारायणराव इति महोदयः आसीत्, वेङ्कटराव महोदयः एतस्य बहु महत् सहकारमपि दत्तवान्। तदारभ्य अत्र कमपि कार्यं कुर्मः, प्रबोधनवर्गं चालयामः, किमपि समावेशं कल्पयामः इत्यादि चिन्तनं प्रतिवर्षम् एषः आनयति स्म। माकन वेङ्कटेश्वर महोदयः अपि बहुवारम् उक्तवान्, अत्र चालयामः किमपि कार्यं महोदय। प्रायः 10 वर्षेभ्यः तेपि श्रान्ताः भूत्वा त्यक्तवन्तः, कुत्रं चालयतु, वयं वदामः एते न शृण्वन्ति इति। भाग्यवशात् अत्र स्थानम् इदानीं लब्धम्। वयम् इदानीं चालितवन्तः। अत्युत्तमम्, अत्यन्त आनन्दकरम्, अत्यन्त शान्तिमयं वातावरणम्, आनन्दकरं वातावरणम्। एतादृशस्थानेषु यदा कदापि एतादृशकार्याणि सम्मेलनानि वा समावेशान् वा चालयामश्चेत् एकाग्रता भवति अस्माकं, व्यग्रता न भवति, झटिति गन्तुमपि अवकाशः नास्ति कुत्रापि गन्तुम्। अतः अत्र चेत् मानसिक एकाग्रता भवति। तदर्थम् एतादृशकार्येषु इतः परमपि समावेशान् कल्पयामः, सम्मेलनानि आयोजयामः, प्रबोधनवर्गादिकानि आयोजयामः। यतः कार्ये एकाग्रता भवति चेत् इदानीं बहून् विषयान् श्रुतवन्तः वेदिकातः, तेषु विषयेषु बहून् विषयान् बहवः लिखितवन्तः, अहं पश्यन् आसम्, बहवः लिखितवन्तः। लेखनाभ्यासः येषां नास्ति, यद्यपि कलाशालायां पठन्ति तत्रापि लेखनाभ्यासः न भवति, अध्यापकः वदन् भवति, एते शृण्वन्तः भवन्ति, समाप्तं, वायुना गतं सर्वम्। अनन्तरं सः किमपि टिप्पणीं ददाति चेत् लिखन्ति, टिप्पणीं न ददाति चेत् वायुपूर्णमेव। तादृशजनाः अपि अत्र लिखितवन्तः इति आनन्दम् अनुभूतवान्। अतः तान् विषयान् पुनः चर्वणं कृत्वा गमनानन्तरं, यतः विस्मरणशीलता सर्वेषां भवति, गमनानन्तरं पुनः यत् लिखितं तस्य चिन्तनं कृत्वा एतादृशानि कार्याणि मयापि करणीयानि, अहमपि करिष्यामि इति चिन्तयन् कार्ये प्रवृत्ताः भवन्तु इति आशासे। एतेन सह साधारणं लौकिकम् एकं विषयमस्ति। सर्वदा परिवर्तनानि भवन्ति, बहुविधानि परिवर्तनानि भवन्ति। केचन महोदय एतत् कार्यं महत् कार्यमस्ति, यथा इदानीं महोदय उक्तवान्, अत्र एतस्मिन् कार्ये शिवरामकृष्णमहोदयः तस्य एतादृशं कार्यं तेन कृतमस्ति यत् अस्माभिः यथा श्रुतं तथा यथा दृष्टं तथा तदनुगुणं तस्य उपरि इतोपि कार्यं यदि दद्मः तर्हि भारः भवति इति भावना आगता। तादृशं कार्यं कृतं। नन्दनभट्ट महोदयः अरे कार्यं किमपि न वदति अस्मान् इति भावयन्तः स्मः, सः समुद्रप्रमाणेन कार्यं कृतवान्। किं वदामः, हिमगिरि इति वदामः वा समुद्रमिति वदामः वा न जानीमः, तादृशं कार्यं कृतवान् अत्र अज्ञात्वा एव। एतादृशकार्यकर्तारः इतोपि वर्धेरन् इति भावनया केषाञ्चन इत्युक्ते यथा इदानीम् उक्तवान् सर्वेषां कार्यकर्तृत्वमस्ति, केषाञ्चन स्वस्थाने दीयते, केषाञ्चन अत्रैव दीयते। व्यवस्थायाः अनुगुणं तत्र स्थानस्य मानसिकता अनुगुणं एवं किञ्चित् लघु परिवर्तनम् अस्ति, तत् किञ्चित् वदामि। कानिचन दायित्वानि अत्र अहं वदामि। डॉक्टर शेखर रेड्डी महोदयः अन्तिमे अस्ति, तिरुपति नगर कार्यदर्शी। डॉक्टर रागी वेंकटाचारी तिरुपति नगर शिक्षण प्रमुखः। श्री केदार गणपति महोदयः चंद्रगिरि नगर संयोजकः। श्री गोवर्धन महोदयः
వెంకటగిరి నగర సంయోజకः శ్రీ లోకేశः रुद्रटूर नगर संयोजकः नास्ति गतवान् आचार्य नारायण रेड्डी महोदयः पुट्टपर्ति नगर संयोजकः विजयलक्ष्मी पलमनेरु नगर संयोजिका फणिकुमारः कड़प नगर संयोजकः नेल्लूरु मध्ये कांचन सन्ति श्री सरसा श्रीनिवास महोदयः जनपद प्रचार प्रमुखः नारिशेट्टी लक्ष्मीनारायण महोदयः नेल्लूरु जनपद संपर्क प्रमुखः श्रीनिवास महोदय हिमसमुद्रं रामचंद्रराव महोदयः प्रकाशम जनपद संयोजकः कशिंकोटा इति एकं मण्डलमस्ति श्रीमती सत्यगायत्री देवी कशिंकोटा मंडल संयोजिका पुरतः श्री श्रीनिवासः कशिंकोटा मंडल सह संयोजकः अनंतपुरम विशाल प्रसाद भट्ट महोदयः अनंतपुर जनपद संयोजकः श्रीमती अरुणा नेल्लूरु बालकेंद्र प्रमुखा श्रीमती राज्यलक्ष्मी नेल्लूरु साप्ताहिक मेलन प्रमुखा एवं कानिचन दायित्वानि अत्र प्रस्तुतानि इतोपि बहूनि सन्ति तत्र स्थानिकजनाः अस्माभिः सह सम्पर्कं कृत्वा ते तत्र वदेयुः इति अस्माकं भावना अस्ति इति कारणतः यतः बहु दायित्वानि सन्ति विशाखपट्टने दायित्वमस्ति इतोपि अन्यस्थानेषु अपि बहूनि दायित्वानि दातव्यानि सन्ति तेषां कृते वयं प्रेषितवन्तः तेपि अचिरे एव भवतः दायित्वघोषणं करिष्यन्ति वयमपि दास्यामः धन्यवादः कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशं घटयामो नवसङ्घटनं रचयामो नवमितिहासं कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशं घटयामो नवसङ्घटनं रचयामो नवमितिहासं नवमन्वन्तरशिल्पिनः राष्ट्रसमुन्नतिकाङ्क्षिणः त्यागधनाः कार्यैकरताः कृतिनिपुणा वयमवीक्षण्णाः कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशं भेदभावनां निरासयन्तः दीनदरिद्रान् समुद्धरन्तः दुःखवितप्तान् समाश्वसन्तः कृतसङ्कल्पान् सदा स्मरन्तः कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशम् प्रगतिपथान्न हि विचलेम परम्परां संरक्षेम प्रगतिपथान्न हि विचलेम परम्परां संरक्षेम समोत्साहिनो निरुद्वेगिनो नित्यनिरन्तरगतिशीलाः कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशं घटयामो नवसङ्घटनं
सम्मेलनं रचयामो नवमितिहासं कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशम्। आदरणीय चंद्रशेखर महोदय, कार्यक्रमे प्रांत सम्मेलने उपस्थिताः सर्वे ज्येष्ठाः भगिन्यः युवानः कार्यकर्तारः च, अत्र मया किमपि वक्तव्यं नास्ति। सामान्यतः संस्कृतभारत्याः कार्यक्रमेषु अथवा अन्यत्रापि समापनम् इति एका पद्धतिः अस्ति। अस्माकम् इतोपि एका विशिष्टपद्धतिः, अन्ते एकं गीतं भवेत् इत्यादि अस्माकम् एका पद्धतिः। तदनुगुणं एषः कार्यक्रमः प्रचलति। दिनद्वयम् अत्र यथा चंद्रशेखर महोदय उक्तवान्, आश्रमस्य उत्तमवायुमण्डलं, स्वादिष्टं भोजनं, परस्परं प्रियवाक्यानि, उपविशति चेत् निद्रा आगच्छति, तादृश एक सुन्दरः परिसरः, तन्मध्ये अस्माकं सम्मेलनं समाप्तिं गच्छत् अस्ति। समाप्तप्रायं 10 निमेषः भवद्भिः किञ्चित् उपवेष्टव्यः। अनन्तरं यथा नन्दनभट्टेन उक्तं, वयं सर्वे अस्माकं कार्यक्षेत्रं गमिष्यामः। महान् सन्तोषः। वयं सर्वे दिनद्वयम् अत्र स्थित्वा प्रेरिताः इति अहं भावयामि, उन्नीताः इति अहं भावयामि। इत्युक्ते अत्र परस्परचर्चा, वायुमण्डलम् इत्यादि कारणेन वयं किञ्चित् उन्नयनं प्राप्तवन्तः इति अहं भावयामि। सहजं यदा एकत्र मिलामः, सहजतया एकः सन्तोषः भवति। बहुकालानन्तरं परस्परमेलनं यदा भवति, सहजतया एकः आनन्दः भवति। तत्र प्रश्नः एव नास्ति। यथा गृहे विवाहः भवति इति चिन्तयतु, बान्धवाः आगच्छन्ति, एक आनन्ददायकं वातावरणं भवति। अत्र इतोपि अधिकं किञ्चित् वेदिकातः अपि ज्ञानस्य अपि समाराधनं भवति, भोजनशालातः अपि समाराधनं भवति इति कारणतः आनन्दद्वयम् अत्र अस्ति। पुनः सायङ्काले आनन्दसभा अपि आसीत् इति कारणतः वयं सर्वे प्रेरिताः। यथा महोदयेन उक्तं, वर्षत्रये एकवारं परस्परमेलनं भवेत् इति, तदर्थमेव उत्साहवर्धनार्थं वयं सर्वे कार्यं कुर्मः अस्माकं क्षेत्रे। तद् कदाचित् क्षेत्रे यदा कार्यं कुर्मः, तत्तु बहु लघुस्वरूपं भवति खलु। बालकेन्द्रं चालयामि, प्रतिदिनं तदेव बालाः, ते एव बालाः आगच्छन्ति, तानेव श्लोकान् पाठयामः, तानेव तर्जनान् वाक्यानि वदामः। तेन अस्माकं कदाचित् एतावदेव वा संस्कृतम् इति भवितुम् अर्हति। यदि अत्र आगमनेन अहम् एकः न, एतादृशः वयं बहवः स्मः इति एकः भावः। तदर्थम् अपि एतादृशसमये कदाचित् एवमपि भवति, दिनद्वयं ह्यः अद्य कदाचित् श्रुतानि एव बहुवारं श्रुतानि स्युः। कतिचन शब्दान् वयं संस्कृतभारती प्रवेशानन्तरं शृण्वन्तः एव स्मः। कार्यकर्ता, सङ्घटनं, कार्यकर्तृनिर्माणं, संस्कृतसम्भाषणम्, इतोपि तादृशशब्दाः सन्ति। बालकेन्द्रं, पत्रालयद्वारा संस्कृतं, गीताकेन्द्रं। प्रायः अत्र आगमनानन्तरं वेदिकातः अपि एतादृशशब्दाः 10 वारं श्रुताः इति अहं चिन्तयामि। यः गोष्ठ्याम् आगच्छति तस्य मुखात् तदागच्छत्येव। मित्राणि, यद्यपि कदाचित् अस्माकम् उपविष्टानां
एषा स्थितिः भवितुमर्हन्ति आरम्भगोष्ठ्याम् एषः अपि उक्तवान् अनन्तरगोष्ठ्याम् आगतवान् एषोऽपि तदेव वदति वस्तुतः एतद् आवश्यकमस्ति अस्माकं जन्मनि अहं चिन्तयामि अस्माकम् एतदेव अस्ति संस्कृतेन भाषणं करणीयं पत्रालयद्वारा संस्कृतस्य छात्रसङ्ग्रहः करणीयः एतदेव अस्माभिः बहुवारं श्रोतव्यं तदेव करणीयमस्ति अतः पुनः पुनः एका घटना मम मनसि आयाति वयं सर्वे जानीमः संघस्य संस्थापकः अस्ति डॉक्टर जी महोदयः डॉक्टर केशव बलिराम हेड्गेवार इति नागपुरे संघस्य नाम राष्ट्रीय स्वयंसेवक संघस्य संस्थापनां कृतवान् कदाचित् सः अपि एवमेव भाषणे हिन्दू इति शब्दः आगच्छत्येव कदाचित् तस्मै एकं भाषणं दत्तवन्तः तादृशविषयः आसीत् तत्र हिन्दू इति विषयः अथवा शब्दः नागच्छेत् इति तादृशविषयः कश्चन दत्तः तत्रापि सः हिन्दू इति विषयम् आनीतवान् इति अहं श्रुतवान् तद्वत् संस्कृतभारती कार्यकर्तारः वयं ज्येष्ठाः ये सन्ति तेषां सर्वेषां मुखे एतद् आगच्छत्येव किं संस्कृतेन सम्भाषणं सङ्घटनं कार्यकर्तृनिर्माणं पत्राचारद्वारा संस्कृतं बालकेन्द्रं तानि एव शब्दाः ते एव शब्दाः पुनः पुनः आयान्ति अस्मिन् जन्मनि सामान्यजनानां समीपं गन्तुम् एते शब्दाः आवश्यकाः एव आरम्भस्तरः एतदेव अस्ति अतः एते शब्दाः पुनः पुनः प्रयुज्यन्ते अस्माभिः अस्माकं क्षेत्रेपि एतादृशमेव कार्यं करणीयं भविष्यति समाजे तु वायुमण्डलं बहु अनुकूलकरमस्ति इति वयं जानीमः बहु अनुकूलकरमस्ति हाँ कदाचित् अस्माकं मनसि चिन्ता भवितुमर्हति तथा नास्ति परन्तु अस्ति तत्र प्रतिदिनं तादृश उदाहरणानि अद्यत्वे वयं द्रष्टुं शक्नुमः संस्कृतसप्ताहः भवति चेत् अद्यत्वे प्रधानमन्त्री महोदय पीएमओ ऑफिस तः अपि संस्कृतेन ट्वीट करोति गत 5-6 दिनेभ्यः पूर्वं संस्कृतविषये किमपि एक दयानिधि मारन् महोदयः संस्कृतविषये धनं न दातव्यं किमर्थम् इति सः प्रश्नं कृतवान् ओम बिर्ला महोदय वयं सर्वे तद् वीडियो दृष्टवन्तः तावत् समाप्तं तदनन्तरं समग्रदेशतः यः उक्तवान् दयानिधि मारन् महोदय तस्य कृते ट्वीट्स द्वारा सन्देशः गच्छति पत्रद्वारा सन्देशः गच्छति मेल द्वारा सन्देशः गच्छति पत्रिकासु प्रतिदिनम् उत्तरभारते सर्वत्र प्रकाशनानि जायमानानि सन्ति किम् पुतलादहनं चलति पुतलादहनं पुतला इत्युक्ते ज्ञायते किल प्रतिकृतिदहनं चलति शोभायात्रा चलति तस्य विरुद्धम् एतत् सर्वं किं द्योतयति समाजे संस्कृतस्य विषये या भावना अस्ति इत्युक्ते एषा प्राचीनकालस्य इत्युक्ते बुलक् कार्ट् युगस्य भाषा इति यादस्ति तद् न एषा भाषा आवश्यकी अद्यत्वे इति भावः जनेषु आगच्छत् अस्ति अतः एव खलु एतादृशपरिवर्तनानि एकः अस्माकं सम्भाषणशिबिरम् आगतवान् सः बहु बुद्धिमान् छात्रः अकस्मात् कुत्रापि सम्भाषणशिबिरस्य सः दृष्टवान् दृष्ट्वा सम्भाषणशिबिरम् आगतवान् सम्भाषणं पठितवान् इतोपि सम्भाषणशिबिरस्य पाठ्यक्रमं दृष्ट्वा तस्य आसक्तिः वर्धिता गीताकेन्द्रं प्रविष्टवान् गीतां पठितवान् तत्र व्याकरणम् इति विषयः तेन ज्ञातः व्याकरणं पठितवान् सः बुद्धिमान् इति कारणतः बहु शीघ्रं पाणिनि अष्टाध्यायी अध्ययनं कृतवान् इदानीम् एकः ऐप् अपि निर्माणं कृतवान् सः कुत्र अस्ति अमेरिका देशे अस्ति अमेरिका इंग्लैंड देशे अस्ति नीलेशः इति अत्र जानी तस्य एक ऐप् अपि अस्ति एवम् अस्माकम् आन्दोलनेन प्रविष्टाः बहवः एतादृशाः संस्कृतमपि पठितवन्तः समाजे एतादृश अनुकूलवायुमण्डलानि एतादृश दशाधिकानि सन्ति अहम् अत्रैव वक्तुं शक्नोमि एवं समाजे एतादृश वायुमण्डलम् अनुकूलवायुमण्डलम् अस्ति प्रकटनं कदाचित् अस्माकं क्षेत्रे अद्य भवेत् श्वः भवेत् एकवर्षानन्तरं भवेत्
परन्तु जनानां मनसि तु संस्कृतम् आवश्यकम् इति भावः दृश्यते। कदाचित् अस्माकं मनसि दुःखं तदर्थमपि भवति, यदा वयं सम्भाषणशिबिरं कुर्मः इति गच्छामः, सम्भाषणशिबिरमस्ति आगच्छन्तु, तदा एकसप्ताहस्य परिश्रमानन्तरमपि एकः एव आगच्छति। वयं किं चिन्तयामः, जनानाम् अद्यत्वे संस्कृतविषये इच्छा नास्ति इति वयं चिन्तयामः। तथा न मित्राणि, भवान् यदा इच्छति जनाः न इच्छन्ति, जनानाम् इदानीं मानसिकता नास्ति, श्वः आगच्छन्ति एव ते। इदानीं किं भवति, अहं यदा इष्ट्वा गतवान् तदा तेषाम् अन्यकार्याणि स्युः। अतः समाजे संस्कृतविषये अनुकूलकरवायुमण्डलम् अस्ति एव। एतादृशपरिस्थितौ कार्यकर्त्रा सता अस्माभिः किं करणीयम् इति विषयः। अत्र बहून् अंशान् वयं चर्चितवन्तः। मम भासते एकः विषयः, तपः करणीयम्। महोदय अपि तं शब्दं प्रयुक्तवान्, तपः करणीयम्। मम स्थाने मम क्षेत्रे किमपि अपेक्षां विना, सामान्यतः संस्कृतस्य विषये एकः आक्षेपः अस्ति। सामान्यतः अहमपि बहुत्र दृष्टवान्। किमित्युक्ते, किञ्चित् भाषायाम् नैपुण्यं प्राप्तवान् इति चिन्तयति, तदा तस्य किञ्चित् व्याकरणं जानाति, 10 सूत्राणि जानाति, तर्हि सः एवम् आसीत्, अनन्तरम् एवं भवति सः तस्य गमनं। भाषायां किञ्चित् सामर्थ्यम् आगच्छति चेत् अहङ्कारः आगच्छति। संस्कृतभारती कार्यकर्तॄणाम् अस्माकं एषः अहङ्कारः कदापि नागच्छेत्, कदापि नागन्तव्यः। यदि सः अहङ्कारः आयाति, स्वयं पतनस्य आरम्भः भवति, संस्कृतस्यापि पतनं भवति, संस्कृतस्य। अतः अस्माभिः मम स्थाने मौनेन कार्यं, मम किमपि स्थानं नावश्यकं, मानं नावश्यकं, कीर्तिः नावश्यकी, किमपि नापेक्षितम्। अहं मम स्थाने मौनेन बालकेन्द्रं चालयामि। तत्र ये बालाः आगच्छन्ति तेषां कृते पाठनं करोमि। मन्दं मन्दं 100 श्लोकान् सर्वे छात्राः जानीयुः, तथा प्रयासं करोमि। मन्दं मन्दम् अमरकोशं पाठयितुं शक्नोमि वा? 10 छात्राः अमरकोशं कतिचन अध्यायानाम् अध्ययनं कुर्वन्ति। एवम् एतत् कर्तुं 10 वर्षाणि आवश्यकानि भवन्ति। भवतु न, अहं प्रयासं करोमि। पत्राचारद्वारा संस्कृतम् अहम् एकं केन्द्रम् आरम्भं करोमि। ये आगच्छन्ति तेभ्यः पाठयामि। मन्दं मन्दं वर्षाभ्यन्तरे 100 छात्रान् करोमि, वर्षद्वयाभ्यन्तरे 100 छात्रान् पाठयामि। एवम् एतादृशः तपः। अहम् एकम् उदाहरणम्, अत्र एतादृश उदाहरणानि अत्र आन्ध्रेपि सन्ति। एकम् उदाहरणं कर्णाटकस्य वक्तुमिच्छामि। एका भगिनी, सा तस्याः पुत्रः विवाहितः अभवत्, पुत्र्याः विवाहः अभवत्। इतः परं किम् इति चिन्तयन्ती आसीत्। तदा संस्कृतभारत्याः परिचयः जातः। शिबिरम् आगतवती। शिबिरम् आगत्य अनन्तरं सा पाठनम् आरब्धवती। पाठनं नाम पठनं, शास्त्रपठनं कृतवती सा। अलङ्कारे विद्वत् कृतवती, वेदान्ते विद्वत् कृतवती। विद्वत् इत्युक्ते एक ट्रेडिशनल् शास्त्राध्ययनस्य एका व्यवस्था, तद् पठितवती सा। गृहिणी पुत्रयोः विवाहानन्तरम् इदानीं तस्याः शिष्याः सहस्रशः सन्ति। 1000 छात्राः सन्ति चेदपि इदानीमपि पाठयति। यत्किमपि वदतु, शास्त्रं पाठयतु, अस्तु, सम्भाषणं पाठयतु, अस्तु, सुरसरस्वती सभा इति शङ्करमठस्य अस्ति, पाठयतु, अस्तु, पत्राचारद्वारा संस्कृतं पाठयतु, न मम बालाः लघु अस्ति, पाठयतु, अस्तु, मम गृहं प्रेषयतु, सर्वेभ्यः पाठयतु। अत्र कन्नडभाषायाः एका उक्तिः अस्ति, एका गृहिणी मनः करोति चेत् एका शाला उद्घाटनम् इव इति। तथा एकस्याः गृहिण्याः मातुः सामर्थ्यम्। अतः वयं सर्वे तादृशसमर्थशालिनः एव। तथा वयम् अस्माकं स्थाने तपः कुर्मः चेत् बहु परिवर्तनानि कर्तुं शक्नुमः। समाजे तु अनुकूलवायुमण्डलं प्रतिदिनं दृश्यते, इतः परम् अधिकं भवति। यथा इदानीम् अत्रैव उक्तवन्तः, एकं संस्कृताध्यापकं ददातु। अत्र कर्णाटकेपि वयम् एकत्र प्रान्तसम्मेलनं कृतवन्तः। गत्वा प्रान्तसम्मेलनम् इति उक्तवन्तः, अनुक्षणम् अनुमतिं दत्तवन्तः।
समापनसमये दिने ते उक्तवन्तः एकं पूर्णकालिकं ददातु, वयम् अत्रैव तस्य व्यवस्थां कुर्मः इति। वयं किं कृतवन्तः, पश्यामः इत्युक्त्वा अनन्तरं गायब। अनन्तरं 2-3 वर्षानन्तरं पुनः सम्मेलनं करणीयम् अभवत्। तदर्थं पुनः तत्रैव गतवन्तः। तदा यः व्यवस्थापकः महोदय आसीत्, महोदय वयम् एवम् उक्तवन्तः, भवान् तु स्पन्दनं न कृतवान्, इदानीं सम्मेलनम् इति पुनः आगतवान्। अस्तु, वयं तु अवसरं दद्मः, सम्मेलनार्थम् अवसरं दत्तवन्तः। सः 2000 जनेभ्यः व्यवस्थां कृतवन्तः। गणपति सच्चिदानन्द आश्रमः मैसूरे अस्ति, भवन्तः सर्वे जानन्ति। पुनः ते सम्मेलनानन्तरं तस्य महोदयस्य नाम तदपि भवन्तः जानीयुः। गणपति सच्चिदानन्द आश्रमे एकः आचार्यः अस्ति, रमणमूर्ति महोदय जानाति? किं न, ते स्वामिनः वंशी कृष्णघनपाठी महोदय तमे, स एव। स उक्तवान्, सम्मेलनं पुनः समाप्तं, स्वामिनः सर्वविध आनुकूल्यानि कल्पितवन्तः। इदानीं वा किञ्चित् चिन्तयन्तु, अत्र अस्माकं मठे बहवः आगच्छन्ति, तेभ्यः पाठयितुं वयम् एकां व्यवस्थां कर्तुम् इच्छामः, एकं जनं ददातु। अस्तु महोदय, अस्माकं हस्ते पूर्णकालिकः पुत्रः अस्ति, अस्तु प्रयत्नं कुर्मः इति पुनः गायब। इत्युक्ते उद्देशपूर्वकं न किमपि कर्तुं न शक्यते, एषा स्थितिः। पुनः इदानीम् अस्मिन् वर्षे वयं तत्रैव गतवन्तः सम्मेलनं कर्तुं, ते आनुकूल्यं कल्पितवन्तः। एवं बहुधा अस्माभिः किं शिरः अवनमय्य दूरे गच्छन्तः भवितव्यं भवति अग्रिमेषु दिनेषु। अतः मम निवेदनमस्ति, वयं यदि स्थाने स्थाने कार्यं कुर्मः तर्हि निश्चयेन बहून् योजयामः, अध्यापकान् सर्वान् निर्मातुं शक्यते। अतः बहु कार्यं करणीयं। समाजे वायुमण्डलम् अधिकं जायमानमस्ति, तेन अग्रे कार्यकर्तॄणाम् उपरि प्रेशर्, यः लोकल् कार्यकर्ता अस्ति तस्य उपरि प्रेशर् आगच्छति। विद्यालयतः दूरवाणी आगच्छति, महोदय अस्मिन् वर्षे वयं संस्कृतस्य आरम्भं कुर्मः, एकम् अध्यापकं प्रेषयतु, वयं 20,000 दद्मः, 30,000 दद्मः, अतः भवान् सूचयतु कति रूप्यकाणि दातव्यम्। एवमपि स्थितिः अस्ति। अतः अस्माकम् उत्तरदायित्वं बहु अस्ति। तदर्थं किं करणीयं, स्थाने स्थाने योजनीयाः तपः करणीयम् इति एकः विषयः। द्वितीयः विषयः, संस्कृतभारती 81 मध्ये एव आरम्भः जातः। सर्वदा दिनेश कामत् महोदय वदति स्म, सः यदा प्रविष्टवान् सङ्घटनम्, अहम् एकः एव श्वेतकेशी अस्मि, अन्ये सर्वे युवकाः सन्ति इति वदति स्म। संस्कृतभारती यूनां सङ्घटनम् इति सः गर्वेण वदति स्म। परन्तु इदानीं तु परिवर्तितम्। इदानीं तदा अहमपि युवकः आसम्, ममपि इदानीं किञ्चित् आयुः, चन्द्रशेखरमहोदयः, सर्वेपि संस्कृतभारती मन्दं ज्येष्ठानां सङ्घटनमपि अस्ति। परन्तु संस्कृतभारत्याः आयुः न्यूनं स्यात्। अत्र यदि पश्यामः 50-50 अस्ति, युवानः अपि सन्ति, ज्येष्ठाः अपि सन्ति। आवश्यकः गृहे ज्येष्ठाः अपि भवेयुः, युवानः अपि भवेयुः, सर्वविधाः भवेयुः, तदा एव सङ्घटनं सम्यक् मार्गे गच्छति। परन्तु युवानः अपि अस्माकं सङ्घटने, अस्माकं नगरे, अस्माकं जनपदे युवानः आनेतव्याः। युवानः सन्ति चेत् उत्साहः अधिकः भवति। सर्वकार्याणि ते वयं किं करणीयम् इति चिन्तनसमये ते सर्वं समापयन्ति। युवानः आवश्यकः। तद्विषये अपि अस्माभिः सर्वैः बहु चिन्तनीयम् इति मम भासते। आन्ध्रे अपि एतस्मिन् विषये बहु आवश्यकता अस्ति इति मम प्रवासे अनुभवबलेन अहं पश्यन् अस्मि। अन्तिमम् एकं विषयं भवतां सर्वेषां सम्मुखे निवेदनं वा आग्रहः वा न जानामि। संस्कृतकार्यं सम्यक् भवितव्यं, बहूनि सम्भाषणशिबिराणि भवितव्यानि इत्यादि भवितव्यानि चेत् पूर्णकालिकः आवश्यकः। पूर्णकालिकः आवश्यकः। आन्ध्रे कति पूर्णकालिकाः सन्ति? एकः अपि नास्ति इति स्थितिः अस्ति।
पूर्णकालिका इत्युक्ते कः? यः एक स्वविद्याभ्यासस्य अनन्तरं विस्तारकः इति वदामि। एकवर्षानन्तरम् एक विद्याभ्यासस्य अनन्तरम् एकवर्षं वर्षद्वयं सः कार्यं करोति, अनन्तरं स्वजीवनं गच्छति। उदाहरणार्थम् अत्र सीताराममहोदयः स्वविद्याभ्यासस्य अनन्तरम् एकवर्षं सः कार्यं कृतम्। एतादृशः 10,000 सन्ति। कर्णाटके 500 सन्ति। अतः अत्रापि आवश्यकाः खलु केषाम् उत्तरदायित्वम्? अतः ये युवानः सन्ति तेषु मम निवेदनं, मम अध्ययनस्य अनन्तरम् आचार्यसमाप्तं भवति, BA समाप्तं भवति, अनन्तरम् एकवर्षं चन्द्रशेखर महोदय अस्ति, महोदय एकवर्षम् अहं समयं ददामि संस्कृतार्थं। कार्यं किं? यत्र प्रेषयन्ति तत्र गत्वा शिबिरचालनं, पत्रालयद्वारा संस्कृतस्य पाठनं, बालकेन्द्रचालनं, गृहेषु गमनं, भोजनं, संस्कृतेन सम्भाषणं, तदेव अस्माकम् एकवर्षकार्यम्। अन्यत् किमपि कार्यं नास्ति। तदर्थं या आवासव्यवस्था, भोजनव्यवस्था, मार्गव्ययस्य व्ययस्य सर्वमपि संस्कृतभारती करोति। गौरव स्यालरी न ददाति, सेवारूपेण एकवर्षं कनिष्ठ न्यूनातिन्यूनम् एकवर्षं कार्यं करणीयम् इति युवसु मम विज्ञप्तिः। द्वितीयं, ये अत्र ज्येष्ठाः वयं स्मः, इदानीम् उदाहरणार्थं तिम्मसमुद्रतः प्राचार्यमहोदयः अस्ति, रामचन्द्रमहोदयः, अन्ये बहवः ज्येष्ठाः अत्र सन्ति, गृहिण्यः सन्ति। अस्माकं सम्पर्के बहवः युवानः भवन्ति। एकः अध्यापकः मनः करोति चेत् सः प्रतिवर्षं 5 जनान् प्रेषयितुं शक्नोति। अध्यापकस्य वचनं छात्राः शृण्वन्ति न इति वक्तुं न शक्नुमः। उत्तमकार्यार्थम् अस्माभिः प्रेरणा देया, गन्तव्यं। सामान्यतः एकवारं वदामः गच्छतु न, गमनपर्यन्तं फालोअप् करणीयं। केवलं पूर्णकालिकविषये इति अहं न वदामि, अध्ययनविषये अपि तेषां तदपि फालोअप् करणीयं। डिग्री समाप्तं गतवान् इति न, अग्रे किं पठति, एतत् पठतु, कुत्र पठति, तत्र गन्तव्यं चेत् किं करणीयं, तत्र मम परिचितः अस्ति, तत्र गच्छतु, तस्मै एतादृशमपि करणीयं। सर्वविधसहायं करणीयं। विस्तारकरूपेण गच्छतु इति अपि अध्यापकैः। ज्येष्ठाः सन्ति, कदाचित् अस्माकं गृहं प्रति कार्यार्थम् आगच्छन्ति कर्मकराः, तेषां पुत्राः भवन्ति, किं करणीयं न जानन्ति। डिग्री समाप्य अनन्तरं किं कुर्वन्ति, अथवा PU समाप्य कुत्रापि JCB ड्रैवर् भवति, अथवा किमपि पेण्ट् कार्यार्थं गच्छति। इत्युक्ते पठनार्थं धनं न भवति, कोऽपि मार्गदर्शकः न भवति। अतः जीवनीयं, पठितुम् इच्छा न भवति। केचन तादृशाः पठितुम् इच्छा न भवति, अथवा सम्यक् मार्गदर्शनं न भवति, त्यजन्ति, कार्यार्थं गच्छन्ति, आजीवनं कर्मकररूपेण कार्यं कुर्वन्ति। यदि अस्माकं सम्पर्के तादृश आगच्छन्ति, एकवर्षं वर्षद्वयं 5 वर्षाणि संस्कृतभारत्याम् आगच्छेत्, सः अग्रे उत्तमकार्यकर्ता भवति, तावदेव न उत्तमजीवनं करोति। सेंट्रल संस्कृत यूनिवर्सिटी लेक्चरर अपि भवितुं शक्नोति। तादृशाः सन्ति। अस्माकं सामान्यपरिवारतः आगतवान्, संस्कृतभारत्याः पूर्णकालिका अभवत्, अनन्तरं लेक्चरर् जातः। एतादृशाः सन्ति। संस्कृतभारतीं प्रति आगमनेन तस्य जीवने महत् परिवर्तनम् आगच्छति। अतः पूर्णकालिकाः आवश्यकाः। आन्ध्रप्रदेशे एकः अपि नास्ति। अस्मिन् वर्षे मम निवेदनमस्ति, न्यूनातिन्यूनं 5 जनाः, अति न्यून, अहं पृष्टः, अति न्यून। तिरुपति अस्ति, तिम्मसमुद्र अस्ति, जिल्लेलमूडि अस्ति, अन्ये अपि जूनियर् कलाशालाः भवन्ति। सामान्यतः मैक्सिमम ड्राप्औट्स् जूनियर् कलाशालायां, जूनियर् द्वितीय PUC समापयन्ति छात्राः, अग्रे पठनं न कुर्वन्ति, किं करणीयम् इति न जानन्ति, कर्मकररूपेण कुत्रापि गच्छन्ति। एषा दुस्थितिः आन्ध्रेपि अस्ति इति अहं भावयामि। अधिकांशः अग्रे पठनार्थं न गच्छन्ति। अतः वयं सर्वे गभीरतया चिन्तयामः,
पूर्णकालिकरूपेण विस्तारकरूपेण अस्माभिः प्रेषणीयाः इति मम निवेदनमस्ति। भवतः अपि अनन्तपुरतः एकः वा स्वयं पूर्णकालिका आसीत् इति कारणतः भवान् नयनं प्राप्तवान्। अतः ये सत्य वयं सर्वे चिन्तयामः, जानीमः पूर्णकालिकस्य आवश्यकता। एतावदेव। महान् सन्तोषः, भवन्तः सर्वे अत्र उपस्थाय दिनद्वयं स्थितवन्तः। अग्रिमेषु दिनेषु कार्यक्षेत्रे वयं सर्वे सम्यक् कार्यं कृत्वा आन्ध्रप्रदेशं ग्रामपर्यन्तं वयं कार्यं नयामः। तावदेव विनिवेद्य अहं विरमामि। धन्यवादः। शान्तिमन्त्रेण अस्य सम्मेलनस्य वयं सम्पूर्तिं कुर्मः। प्रथमां पङ्क्तिम् अहं वदामि, अनन्तरम् अनुवदामः, मिलित्वा वदामः। ॐ सर्वे भवन्तु सुखिनः।